चरकसंहिता विमानस्थानं तृतीयोऽध्यायः। जनपदोध्वंसनीयविमानम्। अथातो जनपदोध्वंसनीयं विमानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। जनपदमण्डले पैचालक्षेत्रे द्विजातिवराध्युषिते काम्पिल्यराजधान्यां भगवान् पुनर्वसुरात्रेयः अन्तेवासिगणपरिवृतः पश्चिमे घर्ममासे गङ्गातीरे वनविचारमनुविचरैचिष्यमग्निवेशमब्रवीत्। दृश्यन्ते हि खलु सौम्य नक्षत्रग्रहगणचन्द्रसूर्यानिलानलानां दिशां चाप्रकृतिभूतानां ऋतुवैकारिका भावाः। अचिरादितो भूरपि च न यथावद्रसवीर्यविपाकप्रभावमोषधीनां प्रतिविधास्यति तद्वियोगाच्चातङ्कप्रायता नियता। तस्मात् प्रागुध्वंसात् प्राक्च भूमेर्विरसीभावादुद्धरध्वं सौम्य भैषज्यानि यावन्नोपहतरसवीर्यविपाकप्रभावाणि भवन्ति। वयञ्चैषां रसवीर्यविपाकप्रभावानुपयोक्ष्यामहे ये चास्माननुकाङ्क्षन्ति यांश्च वयमनुकाङ्क्षामः। न हि सम्यगुद्धृतेषु सौम्य भैषज्येषु सम्यग्विहितेषु सम्यक्चावचारितेषु जनपदोध्वंसकराणां विकाराणां किञ्चित् प्रतीकारगौरवं भवति। एवं वादिनं भगवन्तमात्रेयमग्निवेश उवाच। उद्धृतानि खलु भगवन् भैषज्यानि सम्यग्विहितानि सम्यगवचारितानि च। अपि तु खलु जनपदोध्वंसनमेकेनैव व्याधिना युगपदसमानप्रकृत्याहारदेहबलसात्म्यसत्त्ववयसां मनुष्याणां कस्माद्भवतीति। तमुवाच भगवान् आत्रेयः। एवमसामान्यावतामप्येभिरग्निवेश प्रकृत्यादिभिर्भावैर्मनुष्याणां येऽन्ये भावाः सामान्यास्तद्वैगुण्यात् समानकालाः समानलिङ्गाश्च व्याधयोभिनिर्वर्तमाना जनपदमुध्वंसयन्ति। ते तु खल्विमे भावाः सामान्या जनपदेषु भवन्ति। तद्यथा वायुः उदकं देशः काल इति। तत्र वातमेवंविधमनारोग्यकरं विद्यात्। तद्यथा यथर्तुविषममतिस्तिमितम् अतिचलमतिपरुषम् अतिशीतमत्युष्णम् अतिरूक्षमत्यभिषन्दिनम् अतिभैरवारावमतिप्रतिहतपरस्पर गतिमतिकुण्डलिनमसात्म्यगन्धबाष्पसिकता पांशुधूमोपहतमिति। उदकन्तु खलु अत्यर्थविकृतगन्धवर्णरसस्पर्शं क्लेदबहुलमपक्रान्तजलचरविहङ्गमुपक्षीण जलेशयमप्रीतिकरमपगतगुणं विद्यात्। देशं पुनः प्रकृतिविकृतवर्णगन्धरसस्पर्शं क्लेदबहुलमुपसृष्टं सरीसृपव्यालमशकशलभमक्षिका मूषकोलूकश्माशानिक शकुनिजम्बूकादिभिस्तृणोलूपोपवनवन्तं प्रतानादिबहुलमपूर्ववदवपतितशुष्कनष्टशस्यं धूम्रपवनं प्रध्मातपतत्रिगणमुत्कृष्ट श्वगणमुद्भ्रान्तव्यथितविविधमृगपक्षिसङ्घमुत्सृष्ट नष्ट धर्मसत्यलज्जाचारशीलगुणजनपदं शश्वत्क्षुभितोदीर्णसलिलाशयं प्रततोल्कापातनिर्घातभूमिकम्पमतिभयारावरूपं रूक्षताम्रारुणसिताभ्रजालसंवृतार्कचन्द्रतारकमभीक्ष्णं ससम्भ्रमोद्वेगमिव सत्रासरुदितमिव सतमस्कमिव गुह्यकाचरितमिवाक्रन्दितशब्दबहुलं चाहितं विद्यात्। कालन्तु खलु
यथर्तुलिङ्गाद् विपरीतलिङ्गमतिलिङ्गं हीनलिङ्गै चाहितं व्यवस्येत्। इमानेवं दोषयुक्तांश्चतुरो भावाञ् जनपदोध्वंसकरान् वदन्ति कुशलाः। अतोऽन्यथा भूतांस्तु हितानाचक्षते। विगुणेष्वपि खलु एतेषु जनपदोध्वंसकरेषु भावेषु भेषजेनोपपाद्यमानानामभयं भवति रोगेभ्य इति। भवन्ति चात्र वैगुण्यमुपपन्नानां देशकालानिलाम्भसां गरीयस्त्वं विशेषेण हेतुमत्सम्प्रवक्ष्यते। वाताज्जलै जलाद्देशं देशात्कालं स्वभावतः विद्याद्दुष्परिहार्यत्वाद् गरीयस्तरमर्थवित्। वाय्वादिषु यथोक्तानां दोषाणां तु विशेषवित् प्रतीकारस्य सौकर्ये विद्याल्लाघवलक्षणम्। चतुर्ष्वपि तु दुष्टेषु कालान्तेषु यदा नराः भेषजेनोपपाद्यन्ते न भवन्त्यातुरास्तदा। येषान्न मृत्युसामान्यं सामान्यं न च कर्मणां कर्मपञ्चविधं तेषां भेषजं परमुच्यते। रसायनानां विधिवच्चोपयोगः प्रशस्यते। शस्यते देहवृत्तिश्च भेषजैः पूर्वमुद्धृतैः। सत्यं भूते दयादानं बलयो देवतार्चनं सद्वृत्तस्यानुवृत्तिश्च प्रशमो गुप्तिरात्मनः। हितै जनपदानां च शिवानामुपसेवनं सेवनं ब्रह्मचर्यस्य तथैव ब्रह्मचारिणां। संकथा धर्मशास्त्राणां महर्षीणां जितात्मनां धार्मिकैः सात्विकैर्नित्यं सहास्या वृद्धसम्मतैः। इत्येतद् भेषजं प्रोक्तमायुषः परिपालनं येषामनियतो मृत्युस्तस्मिन् काले सुदारुणे। इति श्रुत्वा जनपदोध्वंसने कारणानि पुनरपि भगवन्तमात्रेयमग्निवेश उवाच। अथ खलु भगवन् कुतो मूलमेषां वाय्वादीनां वैगुण्यमुत्पद्यते येनोपपन्ना जनपदमुध्वंसयन्तीति। तमुवाच भगवान् आत्रेयः सर्वेषामप्यग्निवेश वाय्वादीनां यद्वैगुण्यमुत्पद्यते तस्य मूलमधर्मः तन्मूलं वा सत्कर्म पूर्वकृतं तयोर्योनिः प्रज्ञापराध एव। तद्यथा यदा वै देशनगरनिगमजनपदप्रधाना धर्ममुत्क्रम्याधर्मेण प्रजां वर्तयन्ति तदाश्रितोपाश्रिताः पौरजनपदा व्यवहारोपजीविनश्च तमधर्ममभिवर्धयन्ति। ततः सोऽधर्मः प्रसभन् धर्ममन्तर्धत्ते ततस्तेऽन्तर्हितधर्माणो देवताभिरपि त्यज्यन्ते। तेषां तथान्तर्हितधर्मणाम् अधर्मप्रधानानामपक्रान्तदेवतानां ऋतवो व्यापद्यन्ते। तेन नापो यथाकालं देवो वर्षति न वा वर्षति विकृतं वा वर्षति वाता न सम्यगभिवान्ति। क्षितिर्व्यापद्यते सलिलान्युपशुष्यन्ति। ओषधयः स्वभावं परिहायापद्यन्ते विकृतिं। तत उध्वंसन्ते जनपदाः स्पृश्याभ्यवहार्य दोषात्। तथा शस्त्रप्रभवस्यापि जनपदोध्वंसस्याधर्म एव हेतुर्भवति। येति प्रवृद्धलोभक्रोधमोहमानास्ते दुर्बलानवमत्यात्मस्वजनपरोपघाताय शस्त्रेण परस्परमभिक्रामन्ति परान्वाभिक्रामन्ति परैर्वाभिक्राम्यन्ते। रक्षोगणादिभिर्वा विविधैर्भूतसङ्घैस्तमधर्ममन्यद्वाप्यपचारान्तरमुपलभ्याभिहन्यन्ते। तथाभिशापप्रभवस्याप्यधर्म एव हेतुर्भवति।
ये लुप्तधर्माणो धर्मादपेतास्ते गुरुवृद्धसिद्धर्षिपूज्या नवमत्याहितान्याचरन्ति ततस्ताः प्रजा गुरुवादिभिरभिशप्ता भस्मतामुपयान्ति प्रागेवानेकपुरुषकुलविनाशाय नियतप्रत्ययोपलम्भादनियताश्चापरे प्रागपि चाधर्मादृते नाशुभोत्पत्तिरन्यतोऽभूत् आदिकाले हि अदितिसुतसमौजसोऽतिविमलविपुलप्रभावाः प्रत्यक्षदेवदेवर्षिधर्मयज्ञविधिविधानाः शैलसारसंहतस्थिरशरीराः प्रसन्नवर्णेन्द्रियाः पवनसमबलजवपराक्रमाश्चारुस्फिचोभिरूपप्रमाणाकृतिप्रसादोपचयवन्तः सत्यार्जवान् नृशंस्य दानदमनियमतपोपवास ब्रह्मचर्यव्रतपरा व्यपगतभयरागद्वेषमोहलोभक्रोध शोकमानरोगनिद्रातन्द्रा श्रमक्लमालस्य परिग्रहाश्च पुरुषा बभूवुरमितायुषः तेषामुदारसत्त्वगुणकर्मणामचिन्त्य रसवीर्यविपाकप्रभावगुणसमुदितानि प्रादुर्बभूवुः शस्यानि सर्वगुणसमुदितत्वात् पृथिव्यादीनां कृतयुगस्यादौ भ्रश्यति तु कृतयुगे केषाञ्चिदत्यादानात् साम्पन्निकानां सत्त्वानां शरीरगौरवमासीत् शरीरगौरवाच्छ्रमः श्रमादालस्यम् आलस्यात् संचयः संचयात् परिग्रहः परिग्रहाल्लोभः प्रादुरासीत् कृते ततस्त्रेतायाल्लोभादभिद्रोहः अभिद्रोहान्नृतवचनम् अनृतवचनात् कामक्रोधमानद्वेषपारुष्याभिघातभयतापशोकचिन्तोद्वेगादयः प्रवृत्ताः ततस्त्रेतायान् धर्मपादोऽन्तर्धानमगमत् तस्यान्तर्धानात् युगवर्षप्रमाणस्य पादह्रासः पृथिव्यादेश्च गुणपादप्रणाशोऽभूत् तत्प्रणाशकृतश्च शस्यानां स्नेहवैमल्यरसवीर्यविपाकप्रभावगुणपादभ्रंशः ततस्तानि प्रजाशरीराणि हीयमानगुणपादैराहारविहारैरयथा पूर्वमुपष्टभ्यमानानि अग्निमारुतपरीतानि प्राग्व्याधिभिर्ज्वरादिभिराक्रान्तानि अतः प्राणिनो ह्रासमवापुरायुषः क्रमश इति भवतश्चात्र युगे युगे धर्मपादः क्रमेणानेन हीयते गुणपादश्च भूतानामेवं लोकः प्रलीयते संवत्सरशते पूर्णे याति संवत्सरः क्षयं देहिनामायुषः काले यत्र यन्मानमिष्यते इति विकाराणां प्रागुत्पत्तिहेतुरुक्तो भवति एवं वादिनं भगवन्तमग्निवेश उवाच किन्नु खलु भगवन् नियतकालप्रमाणमायुः सर्वं न वेति तं भगवानुवाच इहाग्निवेशभूतानाम् आयुर्युक्तिमपेक्षते दैवे पुरुषकारे च स्थितं ह्यस्य बलाबलम् दैवमात्मकृतं विद्यात् कर्म यत् पौर्वदेहिकं स्मृतः पुरुषकारस्तु क्रियते यदिहापरम् बलाबलविशेषोऽस्ति तयोरपि च कर्मणोः दृष्टं हि त्रिविधं कर्म हीनं मध्यममुत्तमम् तयोरुदारयोर्युक्तिर्दीर्घस्य च सुखस्य च नियतस्यायुषो हेतुर्विपरीतस्य चेतरा मध्यमा मध्यमस्येष्टा कारणं शृणु चापरं दैवं पुरुषकारेण दुर्बलं ह्युपहन्यते दैवेन चेतरत्कर्म विशिष्टेनोपहन्यते दृष्ट्वा यदेके मन्यन्ते नियतं मानमायुषः
कर्म किञ्चित् क्वचित् काले विपाके नियतं महत् किञ्चित्त्वकालनियतं प्रत्ययैः प्रतिबोध्यते। तस्मादुभयदृष्टत्वादेकान्तग्रहणमसाधु निदर्शनमपि च अत्रोदाहरिष्यामः। यदि हि नियतकालप्रमाणमायुः सर्वं स्यात् तदायुष्कामाणान्न मन्त्रौषधिमणिमङ्गलबल्युपहार होमनियमप्रायश्चित्तोपवास स्वस्त्ययनप्रणिपातगमनाद्याः क्रिया इष्टयश्च प्रयोज्येरन्। नोद्भ्रान्तचण्डचपलगोजोष्ट्रखरतुरगमहिषादयः पवनादयश्च दुष्टाः परिहार्याः स्युः न प्रपातगिरिविषमदुर्गाम्बुवेगाः। तथा न प्रमत्तोन्मत्तोद्भ्रान्तचण्डचपल मोहलोभाकुलमतयः नारयः न प्रवृद्धोऽग्निः च विविधविषाश्रयाः सरीसृपोरगादयः न साहसं नादेशकालचर्या न नरेन्द्रप्रकोप इति। एवमादयो हि भावा नाभावकराः स्युः आयुषः सर्वस्य नियतकालप्रमाणत्वात्। न चानभ्यस्ताकालमरणभयनिवारकाणामकालमरणभयमागच्छेत् प्राणिनां व्यर्थाश्चारम्भकथाप्रयोगबुद्धयः स्युर्महर्षीणां रसायनाधिकारे। नापीन्द्रो नियतायुषं शत्रुं वज्रेणाभिहन्यात् नाश्विनावार्तं भेषजेनोपपादयेताम्। न महर्षयो यथेष्टमायुस्तपसा प्राप्नुयुः न च विदितवेदितव्या महर्षयः ससुरेशाः सम्यक् पश्येयुरुपदिशेयुराचरेयुर्वा। अपि च सर्वचक्षुषामेतत्परै यदैन्द्रै चक्षुः इदै चाप्यस्माकं तेन प्रत्यक्षं यथा पुरुषसहस्राणामुत्थायोत्थायाहवम् कुर्वतामकुर्वतां चातुल्यायुष्त्वं तथा जातमात्राणामप्रतीकारात् प्रतीकाराच्च अविषविषप्राशिनां चाप्यतुल्यायुष्त्वमेव। न च तुल्यो योगक्षेम उदपानघटानां चित्रघटानां चोत्सीदताम्। तस्माद्हितोपचारमूलै जीवितम् अतो विपर्ययान् मृत्युः। अपि च देशकालात्मगुणविपरीतानां कर्मणामाहारविकाराणां च क्रमोपयोगः सम्यक् त्यागः सर्वस्य चातियोगायोगमिथ्यायोगानां सर्वातियोगसन्धारणम् असन्धारणमुदीर्णानां च गतिमतां साहसानां च वर्जनम्। आरोग्यानुवृत्तौ हेतुमुपलभामहे सम्यगुपदिशामः सम्यक् पश्यामश्चेति। अतः परमग्निवेश उवाच एवं सत्यनियतकालप्रमाणायुषां भगवन् कथं कालमृत्युरकालमृत्युर्वा भवतीति। तमुवाच भगवानात्रेयः श्रूयतामग्निवेश यथा यानसमायुक्तोऽक्षः प्रकृत्यैवाक्षगुणैरुपेतः स च सर्वगुणोपपन्नो वाह्यमानो यथा कालं स्वप्रमाणक्षयादेवावसानं गच्छेत् तथायुः शरीरोपगतं बलवत्प्रकृत्या यथावदुपचर्यमाणं स्वप्रमाणक्षयादेवावसानं गच्छति स मृत्युः काले। यथा च स एवाक्षोऽतिभाराधिष्ठितत्वाद् विषमपथादपथादक्षचक्रभङ्गाद् बाह्यवाहकदोषादणिमोक्षादनुपाङ्गात् पर्यसनाच्चान्तरावसानमापद्यते तथायुरपि अयथाबलमारम्भाद् अयथाग्नि अभ्यवहरणाद्
विषमाभ्यावहरणाद् विषमशरीरन्यासाद् अतिमैथुनादसत्संश्रयाद् उदीर्णवेगविनिग्रहाद् विधार्यवेगाविधारणाद् भूतविषवायवग्नि उपतापादभिघाताद् आहारप्रतिकारविवर्जनाच्चान्तरावसानमापद्यते समृत्युरकाले। तथा ज्वरादीनपि आतङ्कान् मिथ्योपचरितान् अकालमृत्यून् पश्याम इति। अथाग्निवेशः पप्रच्छ किन्नु खलु भगवन् ज्वरितेभ्यः पानीयमुष्णं प्रयच्छन्ति भिषजो भूयिष्ठन् न तथा शीतम् अस्ति च शीतसाध्योऽपि धातुर्ज्वरकर इति। तमुवाच भगवान् आत्रेयः ज्वरितस्य कायसमुत्थानदेशकालान् अभिसमीक्ष्य पाचनार्थं पानीयमुष्णं प्रयच्छन्ति भिषजः। ज्वरो हि आमाशयसमुत्थः प्रायो भेषजानि च आमाशयसमुत्थानां विकाराणां पाचनवमनापतर्पणसमर्थानि भवन्ति पाचनार्थं च पानीयमुष्णम्। तस्मादेतज्ज्वरितेभ्यः प्रयच्छन्ति भिषजो भूयिष्ठम्। तद्धि तेषां पीतं वातमनुलोमयति अग्निचोदर्यमुदीरयति क्षिप्रैर्जरां गच्छति श्लेष्माणं परिशोषयति स्वल्पमपि च पीतं तृष्णाप्रशमनायोपकल्पते। तथा युक्तमपि चैतन्नात्यर्थोत्सन्नपित्ते ज्वरे सदाहभ्रमप्रलापातिसारे वा प्रदेयम्। उष्णेन हि दाहभ्रमप्रलापातिसारा भूयोऽभिवर्धन्ते शीतेन चोपशाम्यन्तीति। भवति चात्र शीतेनोष्णकृतान् रोगान् शमयन्ति भिषग्विदः ये तु शीतकृता रोगास्तेषामुष्णं भिषग्जितम्। एवमितरेषामपि व्याधीनां निदानविपरीतं भेषजं भवति। यथा अपतर्पणनिमित्तानां व्याधीनां नान्तरेण पूरणमस्ति शान्तिः, तथा पूरणनिमित्तानां व्याधीनां नान्तरेणापतर्पणम्। अपतर्पणमपि च त्रिविधं लङ्घनं लङ्घनपाचनं दोषावसेचनै चेति। तत्र लङ्घनमल्पबलदोषाणां लङ्घनेन हि अग्निमारुतवृद्ध्या वातातपपरीतमिवाल्पमुदकमल्पो दोषः प्रशोषमापद्यते। लङ्घनपाचने तु मध्यबलदोषाणां लङ्घनपाचनाभ्यां हि सूर्यसन्तापमारुताभ्यां पांशुभस्मावकिरणैरिव चानतिबहूदकं मध्यबलो दोषः प्रशोषमापद्यते। बहुदोषाणां पुनर्दोषावसेचनमेव कार्यं। न हि अभिन्ने केदारसेतौ पल्वलाप्रसेकोऽस्ति तद्वद् दोषावसेचनम्। दोषावसेचनमन्यद्वा भेषजं प्राप्तकालमप्यातुरस्य नैवं विधस्य कुर्यात्। तद्यथा अनपवादप्रतीकारस्य अधनस्यापरिचारकस्य वैद्यमानिनश्चण्डस्यासूयकस्य तीव्राधर्मारुचेरतिक्षीणबलमांसः शोणितस्यासाध्यरोगोपहतस्य मुमूर्षुलिङ्गान्वितस्य चेति। एवंविधं हि आतुरमुपचरन् भिषक् पापीयसा यशसा योगमृच्छतीति। भवति चात्र तदा त्वे चानुबन्धे वा यस्य स्यादशुभं फलं कर्मणस्तन्न कर्तव्यमेतद्बुद्धिमतां मतम्। अल्पोदकद्रुमो यस्तु प्रवातः प्रचुरातपः ज्ञेयः स जाङ्गलो देशः स्वल्परोगतमोऽपि च। प्रचुरोदकवृक्षो यो निवातो दुर्लभातपः अनूपो बहुदोषश्च
समः साधारणो मतः। तत्र श्लोकाः पूर्वरूपाणि सामान्या हेतवः सस्वलक्षणाः देशोध्वंसस्य भैषज्यं हेतूनां मूलमेव च प्राग्विकारसमुत्पत्तिरायुषश्च क्षयक्रमः मरणं प्रति भूतानां कालाकालविनिश्चयः यथा चाकालमरणं यथायुक्तं च भेषजं सिद्धिं यात्यौषधं येषां न कुर्याद्येन हेतुना तदात्रेयोऽग्निवेशाय निखिलं सर्वमुक्तवान् देशोध्वंसनिमित्तीये विमाने मुनिसत्तमः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने जनपदोध्वंसनीयविमानं नाम तृतीयोऽध्यायः।